जयन्तीं पद्मे सदां पद्मवर्णां काम्योपहवे श्रियं प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमिं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोदविगवः कश्चित्फलानि तथावदन्तु मायान्तराय स्वाया लक्ष्मी उपैतुमां देवता कृतिशामणया सह प्रादुर्भूतोऽस्मि वृद्धिं ददातु मे शुद्धपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं वृद्धिं च सर्वां निर्णुद्मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीमीश्वरीं सर्वभूतानां दाम्योपहवे श्रिया काममाकोतिम्बा च सत्यमसीमहि वसूनां रूपमन्यस्य मयि श्रीत्रयतां कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वाचय मे कुले मातरं पद्ममालिनी आपश्यजं विद्धानि चिक्लीतापमे गृहे निजदेवीं मातरं त्रियं वाचय मे कुले आरतां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहां यतरणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्वस्वान् विन्देयं पुरुषाणां यशुरे प्रयतो भूत्वा दुह्यादाच मन्वहां सुप्तं पञ्चदशर्चं च श्रीकामा सततं जपे विष्णुपत्नै च धीमहि तन्नो लक्ष्मी प्रचोदयात् विद्महे कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात्।